नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। गुजरात राज्ये खाव्दा देशे 3.30 गिगावाट् शेषियुक्तः बृहत्तमं सौरोर्जसंभरणकेन्द्रम् अदानी ग्रीन एनर्जी लिमिटेड विजयपूर्वम् उपस्थापयत्। केवलं 10 मासाभ्यन्तरे निर्माणं पूर्तीकृता एषा पद्धतिश्च विश्वे अत्यन्तं वेगेन निर्मिता बृहत्तम बैटरी संभरणशाला च भवति। दिनकाले उत्पन्नमानम् अधिक पुनरुपयोग ऊर्जं संभृत्य वैद्युतेः आവശ്यानुसारं सूर्यप्रकाशस्य वातस्य च ऊनत्वे बहिर्गमयितुमनेन शक्यते। एतद्वारा च वैद्युति वितरणं सुरक्षितरूपेण अनवरतं वितरयितुं च शक्यते। उद्देशं 10 लक्षं गृहेषु एकदिनं पर्याप्तं वैद्युतिं प्रदातुं संभरणकेन्द्रः शक्नोति। अतीतेषु वर्षेषु वर्तमान गिगावाट् शेषिः वर्धापयितुं च शक्यते। सत्वरविकासे प्राप्तस्य विഴിഞ്ഞം नौनिस्थानस्य भाविकाले बृहत् कर्मपद्धत्यः आविष्कृत्य अदानी संघः अन्ताराष्ट्र नौनिस्थानरूपेण ख्यातिं प्राप्तस्य विഴിഞ്ഞം नौनिस्थानस्य अनन्तरा पद्धतिः करमार्गेण वस्तूनां गमनागमनम् एव। जून् मासस्य द्वितीयवारात् प्रभृति कण्टैनर् सहितानि बृहत् वस्तुवाहनानि स्थलमार्गेण प्रयाणं कुर्वन्ति। नौनिस्थानात् देशीयमार्गं प्रति सम्बन्ध्य निर्मितनूतनरथ्यायाः अपि निर्माणं पूर्तीकृतम् अस्ति। धन्यवादः।